अथ राहु पंचविंशति नाम स्तोत्रम्। राहुर्दानवमन्त्री च सिंहिका चित्तनन्दनः। अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः। रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः। ग्रहराजः सुधापायी राकातिथ्यभिलाषुकः। कालदष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः। विधुन्तुदः सौहिकेयो घोररूपो महाबलः। ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः। पंचविंशति नामानि स्मृत्वा राहुं सदा नरः। यः पठेन्महती पीडा तस्य नश्यति केवलम्। आरोग्यं पुत्रमतुलां श्रियं धान्यं पशूंस्तथा ददाति राहुस्तस्मै। यः पठते स्तोत्रमुत्तमम् सततं पठते यस्तु जीवेद्वर्षशतं नरः। इति श्रीस्कन्दपुराणे श्री राहु पंचविंशति नाम स्तोत्रं सम्पूर्णम्। अथ राहु पंचविंशति नाम स्तोत्रम्। राहुर्दानवमन्त्री च सिंहिका चित्तनन्दनः। अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः। रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः। ग्रहराजः सुधापायी राकातिथ्यभिलाषुकः। कालदष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः। विधुन्तुदः सौहिकेयो घोररूपो महाबलः। ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः। पंचविंशति नामानि स्मृत्वा राहुं सदा नरः। यः पठेन्महती पीडा तस्य नश्यति केवलम्। आरोग्यं पुत्रमतुलां श्रियं धान्यं पशूंस्तथा ददाति राहुस्तस्मै। यः पठते स्तोत्रमुत्तमम् सततं पठते यस्तु जीवेद्वर्षशतं नरः। इति श्रीस्कन्दपुराणे श्री राहु पंचविंशति नाम स्तोत्रं सम्पूर्णम्। अथ राहु पंचविंशति नाम स्तोत्रम्। राहुर्दानवमन्त्री च सिंहिका चित्तनन्दनः। अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः। रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः। ग्रहराजः सुधापायी राकातिथ्यभिलाषुकः। कालदष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः। विधुन्तुदः सौहिकेयो घोररूपो महाबलः। ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः। पंचविंशति नामानि स्मृत्वा राहुं सदा नरः। यः पठेन्महती पीडा तस्य नश्यति केवलम्। आरोग्यं पुत्रमतुलां श्रियं धान्यं पशूंस्तथा ददाति राहुस्तस्मै। यः पठते स्तोत्रमुत्तमम् सततं पठते यस्तु जीवेद्वर्षशतं नरः। इति श्रीस्कन्दपुराणे श्री राहु पंचविंशति नाम स्तोत्रं सम्पूर्णम्। अथ राहु पंचविंशति नाम स्तोत्रम्। राहुर्दानवमन्त्री च सिंहिका चित्तनन्दनः।
अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजः सुधापायी राकातिथ्यभिलासुकः कालदष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुन्तुदः सौहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशूंस्तथा ददाति राहुस्तस्मै यः पठते स्तोत्रमुत्तमं सततं पठते यस्तु जीवेद्वर्षशतं नरः इति श्रीस्कन्दपुराणे श्री राहु पंचविंशतिनाम स्तोत्रं सम्पूर्णम्। अथ राहु पंचविंशतिनाम स्तोत्रम्। राहुर्दानवमन्त्री च सिंहिका चित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजः सुधापायी राकातिथ्यभिलासुकः कालदष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुन्तुदः सौहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशूंस्तथा ददाति राहुस्तस्मै यः पठते स्तोत्रमुत्तमं सततं पठते यस्तु जीवेद्वर्षशतं नरः इति श्रीस्कन्दपुराणे श्री राहु पंचविंशतिनाम स्तोत्रं सम्पूर्णम्। अथ राहु पंचविंशतिनाम स्तोत्रम्। राहुर्दानवमन्त्री च सिंहिका चित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजः सुधापायी राकातिथ्यभिलासुकः कालदष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुन्तुदः सौहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशूंस्तथा ददाति राहुस्तस्मै यः पठते स्तोत्रमुत्तमं सततं पठते यस्तु जीवेद्वर्षशतं नरः इति श्रीस्कन्दपुराणे श्री राहु पंचविंशतिनाम स्तोत्रं सम्पूर्णम्। अथ राहु पंचविंशतिनाम स्तोत्रम्। राहुर्दानवमन्त्री च सिंहिका चित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः
ग्रहराजः सुधापायी राकातिथ्यभिलासुकः कालदष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुन्तुदः सौहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशूंस्तथा ददाति राहुस्तस्मै यः पठते स्तोत्रमुत्तमम् सततं पठते यस्तु जीवेद्वर्षशतं नरः इति श्रीस्कन्दपुराणे श्री राहु पंचविंशतिनाम स्तोत्रं सम्पूर्णम्। अथ राहु पंचविंशतिनाम स्तोत्रम्। राहुर्दानवमन्त्री च सिंहिकाचित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजः सुधापायी राकातिथ्यभिलासुकः कालदष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुन्तुदः सौहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशूंस्तथा ददाति राहुस्तस्मै यः पठते स्तोत्रमुत्तमम् सततं पठते यस्तु जीवेद्वर्षशतं नरः इति श्रीस्कन्दपुराणे श्री राहु पंचविंशतिनाम स्तोत्रं सम्पूर्णम्। अथ राहु पंचविंशतिनाम स्तोत्रम्। राहुर्दानवमन्त्री च सिंहिकाचित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजः सुधापायी राकातिथ्यभिलासुकः कालदष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुन्तुदः सौहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशूंस्तथा ददाति राहुस्तस्मै यः पठते स्तोत्रमुत्तमम् सततं पठते यस्तु जीवेद्वर्षशतं नरः इति श्रीस्कन्दपुराणे श्री राहु पंचविंशतिनाम स्तोत्रं सम्पूर्णम्। अथ राहु पंचविंशतिनाम स्तोत्रम्। राहुर्दानवमन्त्री च सिंहिकाचित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजः सुधापायी राकातिथ्यभिलासुकः कालदष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः
विधुन्तुदः सौहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशूंस्तथा ददाति राहुस्तस्मै यः पठते स्तोत्रमुत्तमम् सततं पठते यस्तु जीवेद्वर्षशतं नरः इति श्रीस्कन्दपुराणे श्री राहु पंचविंशतिनाम स्तोत्रं सम्पूर्णम्। अथ राहु पंचविंशतिनाम स्तोत्रम्। राहुर्दानवमन्त्री च सिंहिका चित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजः सुधापायी राकातिथ्यभिलाषुकः कालदष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुन्तुदः सौहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशूंस्तथा ददाति राहुस्तस्मै यः पठते स्तोत्रमुत्तमम् सततं पठते यस्तु जीवेद्वर्षशतं नरः इति श्रीस्कन्दपुराणे श्री राहु पंचविंशतिनाम स्तोत्रं सम्पूर्णम्। अथ राहु पंचविंशतिनाम स्तोत्रम्। राहुर्दानवमन्त्री च सिंहिका चित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजः सुधापायी राकातिथ्यभिलाषुकः कालदष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुन्तुदः सौहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशूंस्तथा ददाति राहुस्तस्मै यः पठते स्तोत्रमुत्तमम् सततं पठते यस्तु जीवेद्वर्षशतं नरः इति श्रीस्कन्दपुराणे श्री राहु पंचविंशतिनाम स्तोत्रं सम्पूर्णम्। अथ राहु पंचविंशतिनाम स्तोत्रम्। राहुर्दानवमन्त्री च सिंहिका चित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजः सुधापायी राकातिथ्यभिलाषुकः कालदष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुन्तुदः सौहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः
पञ्चविंशति नामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशूंस्तथा ददाति राहुस्तस्मै यः पठते स्तोत्रमुत्तमं सततं पठते यस्तु जीवेद्वर्षशतं नरः इति श्रीस्कन्दपुराणे श्री राहु पंचविंशति नाम स्तोत्रं सम्पूर्णम्। अथ राहु पंचविंशति नाम स्तोत्रम्। राहुर्दानवमन्त्री च सिंहिका चित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजः सुधापायी राकातिथ्यभिलाषुकः कालदष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुन्तुदः सौहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः पञ्चविंशति नामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशूंस्तथा ददाति राहुस्तस्मै यः पठते स्तोत्रमुत्तमं सततं पठते यस्तु जीवेद्वर्षशतं नरः इति श्रीस्कन्दपुराणे श्री राहु पंचविंशति नाम स्तोत्रं सम्पूर्णम्। अथ राहु पंचविंशति नाम स्तोत्रम्। राहुर्दानवमन्त्री च सिंहिका चित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजः सुधापायी राकातिथ्यभिलाषुकः कालदष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुन्तुदः सौहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः पञ्चविंशति नामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशूंस्तथा ददाति राहुस्तस्मै यः पठते स्तोत्रमुत्तमं सततं पठते यस्तु जीवेद्वर्षशतं नरः इति श्रीस्कन्दपुराणे श्री राहु पंचविंशति नाम स्तोत्रं सम्पूर्णम्। अथ राहु पंचविंशति नाम स्तोत्रम्। राहुर्दानवमन्त्री च सिंहिका चित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजः सुधापायी राकातिथ्यभिलाषुकः कालदष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुन्तुदः सौहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः पञ्चविंशति नामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा
तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशूंस्तथा ददाति राहुस्तस्मै यः पठते स्तोत्रमुत्तमम् सततं पठते यस्तु जीवेद्वर्षशतं नरः इति श्रीस्कन्दपुराणे श्री राहु पंचविंशति नाम स्तोत्रं सम्पूर्णम्। अथ राहु पंचविंशति नाम स्तोत्रम्। राहुर्दानवमन्त्री च सिंहिका चित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजः सुधापायी राकातिथ्यभिलाषुकः कालदष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुन्तुदः सौहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः पंचविंशति नामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशूंस्तथा ददाति राहुस्तस्मै यः पठते स्तोत्रमुत्तमम् सततं पठते यस्तु जीवेद्वर्षशतं नरः इति श्रीस्कन्दपुराणे श्री राहु पंचविंशति नाम स्तोत्रं सम्पूर्णम्। अथ राहु पंचविंशति नाम स्तोत्रम्। राहुर्दानवमन्त्री च सिंहिका चित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजः सुधापायी राकातिथ्यभिलाषुकः कालदष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुन्तुदः सौहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः पंचविंशति नामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशूंस्तथा ददाति राहुस्तस्मै यः पठते स्तोत्रमुत्तमम् सततं पठते यस्तु जीवेद्वर्षशतं नरः इति श्रीस्कन्दपुराणे श्री राहु पंचविंशति नाम स्तोत्रं सम्पूर्णम्। अथ राहु पंचविंशति नाम स्तोत्रम्। राहुर्दानवमन्त्री च सिंहिका चित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजः सुधापायी राकातिथ्यभिलाषुकः कालदष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुन्तुदः सौहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः पंचविंशति नामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशूंस्तथा ददाति राहुस्तस्मै
यः पठते स्तोत्रमुत्तमं सततं पठते यस्तु जीवेद्वर्षशतं नरः। इति श्रीस्कन्दपुराणे श्री राहु पंचविंशति नाम स्तोत्रम संपूर्णम्। अथ राहु पंचविंशति नाम स्तोत्रम्। राहुर्दानव मंत्री च सिंहिका चित्तनंदनः अर्धकायः सदा क्रोधी चंद्रादित्य विमर्दनः रौद्रो रुद्र प्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजः सुधापायी राकातिथ्यभिलाषुकः कालदष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुन्तुदः सौहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः पंचविंशति नामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशूंस्तथा ददाति राहुस्तस्मै यः पठते स्तोत्रमुत्तमं सततं पठते यस्तु जीवेद्वर्षशतं नरः। इति श्रीस्कन्दपुराणे श्री राहु पंचविंशति नाम स्तोत्रम संपूर्णम्। अथ राहु पंचविंशति नाम स्तोत्रम्। राहुर्दानव मंत्री च सिंहिका चित्तनंदनः अर्धकायः सदा क्रोधी चंद्रादित्य विमर्दनः रौद्रो रुद्र प्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजः सुधापायी राकातिथ्यभिलाषुकः कालदष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुन्तुदः सौहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः पंचविंशति नामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशूंस्तथा ददाति राहुस्तस्मै यः पठते स्तोत्रमुत्तमं सततं पठते यस्तु जीवेद्वर्षशतं नरः। इति श्रीस्कन्दपुराणे श्री राहु पंचविंशति नाम स्तोत्रम संपूर्णम्। जो साधक इस केतु पंचविंशति नाम स्तोत्र का पाठ करता है उसको केतुजन्य जितनी भी पीड़ाएं होती हैं उन सभी से छुटकारा मिलता है और उसके घर में सुख समृद्धि वास करती है। पूरा वीडियो देखने के लिए धन्यवाद। यदि चैनल में नए हैं तो चैनल को सब्सक्राइब अवश्य करें, साथ ही बेल आइकन प्रेस करें एवं कमेंट बॉक्स में अपनी राय अवश्य दें। अगर फेसबुक में देख रहे हैं तो पेज को फॉलो करें। मिलते हैं अगली वीडियो में, तब तक के लिए जय श्री कृष्ण, जय श्री राधे।